ശ്രീരാമ സൗമിത്രി ദയാമയായ ൗമിത്രീജായേദടനാദിത്യകൂജാർച്ചിതീനീലകൈദ്യാപ്രവാഹേന്ദു ജഡാഥരായ त्रिलोचनाय स्मरकालहन्त्रे समस्तदेवैरभिपूजिताय श्रीवैद्यनाथाय नमः शिवाय भक्तप्रियाय त्रिपुरान्तकाय पिनाकिने दुष्टहराय नित्यम् प्रत्यक्षलीलाय मनुष्यलोके श्रीवैद्यनाथाय नमः शिवाय प्रभूतवादादिसमस्तरोगप्रणाशकर्त्रे मुनिवन्दिताय प्रभाकरेन्दग्निविलोचनाय श्रीवैद्यनाथाय नमः शिवाय वाक् श्रोत्रनेत्राङ्घ्रिभिहीनजन्तो वाक् श्रोत्रनेत्राङ्घ्रिसुखप्रदाय कुष्ठादि सर्वोन्नतरोगहन्त्रे श्रीवैद्यनाथाय नमः शिवाय वेदान्तवेद्याय जगन्मयाय योगीश्वरध्येयपदाम्बुजाय त्रिमूर्तिरूपाय सहस्रनाम्ने श्रीवैद्यनाथाय नमः शिवाय स्वतीर्थमृत्वस्मभृदङ्गभाचाम् पिशाच आत्मस्वरूपाय शरीर शरीरभाजा श्री वैद्यनाथा नम शिवायनीलकंठा वृषध स्रृगंधस्शोिताय सुभाग्यदाय श्रीवैद्यनाथाय नमः शिवाय वालाम्बिकेश वैद्येश भवरोगहरेति च जपेन्नामत्रयं नित्यं महारोगनिवारणं महादेव महादेव महादेवदेव महादेव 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 देवा महादेव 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 देवा महादेव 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 देवा